नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् ब्रह्मणः तवः भुवननिर्मितिश्च इति नवमदशकात् समुद्धृतः सप्तमः श्लोकः अत्राहं पठामि। श्रुतिप्रगरदर्शितप्रचुरवैभव श्रीपदे हरे जय जय प्रभो पदमुपैषिदिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितो कर्मठाम् इति द्रुहिणवर्णित स्वगुणबंहिमा पाहि माम्। अतः श्लोकस्य पदच्छेदः श्रुतिप्रगरदर्शितप्रचुरवैभव श्रीपदे हरे जय जय प्रभो पदम् उपैषि दिष्ट्या दृशोः कुरुष्व धियम् आशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णित स्वगुणबंहिमा पाहि माम्। अथ श्लोकस्य अस्य अन्वयः। श्रुतिप्रगरदर्शितप्रचुरवैभव श्रीपदे हरे जय जय प्रभो दिष्ट्या दृशोः पदम् उपैषि आशु मे धियं भुवननिर्मितौ कर्मठां कुरुष्व इति द्रुहिणवर्णितस्वगुणबंहिमा मां पाहि। अनन्तरं श्लोकस्य सारांशश्च अहं पठामि, भवन्तः शृण्वन्तु। समस्तवेदसमूहे स्पष्टीकृतः अद्भुतप्रभावयुक्तः लक्ष्मीदेव्याः कान्तयुक्तश्च हे विभो महाविष्णु भवान् सदा जयतु। हे भगवन् भाग्यवशात् भवान् मम हृदि गोचरे विषयीभूतः अस्ति। झटित्येव प्रपञ्च सृष्ट्यर्थं मम धिषणां सज्जीकरोतु। इत्थं ब्रह्मणा वर्णितः गुणबाहुल्ययुक्तः भवान् मम आमयान् दूरीकरोतु। धन्यवादः।